करिष्यमानस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ श्रीमहागणपतिं ध्यायामि। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विनायकः। धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः। द्वादशैकानि नामानि यः पटे शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। अभीक्षितार्थसिद्ध्यर्थम् पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। अनेन ध्यानेन महागणपतिः प्रीयता। वास्तु पुरुषध्यानम् पूर्वमासीन्महानुग्रहः सर्वभूतभयङ्करः सदेवैर्निहतो भूमौ स वास्तु पुरुषस्मृतः। यावद्भूमिस्थिरा लोके तावद्वास्त्वसुरस्थितः। संहारे तु लयं याति देवैः सर्वग्रहादिभिः। विस्तरोऽस्य समन्ताश्च शतकोटिस्तु योजनः। संस्थितोऽसौ धरां व्याप्य प्रोत्थानः कृष्णवर्णकः। वास्त्वीश नामा असुरोऽधिकायो देवैः पुरा दत्तवरोऽभिपूज्यः। शेतेश भूम्यां प्रविसार्य पादौ हस्तौ तथा गोवदनः सदैव। ईशानस्य शिरो निवेशितमभूत् वास्तोष्पतेर्मारुते वह्नौ चापि करद्वयं पदयुगम् नक्तं चराशास्थितम्। अन्धकासुरसङ्ग्रामे पुरा क्रुद्धस्य शूलिनः अपतत्स्वेदपानीयम् ललाटाद्भुविभीषणम्। आकुञ्चितकरं वास्तुम् उत्थानमसुराकृतिम् स्मरेत् पूजासु कुट्यादि निवेशे त्वधराननम्। जानुनीकोत्पराशक्ते दिशि वातहुताशयोः मैत्र्यां पादपुटौ रौद्र्यां शिरोऽस्य हृदयेऽञ्जलिः। सङ्कल्पः शुक्लाम्बरधरं
विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्न उपशान्तये। ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थम् शुभे शोभने मुहूर्ते आद्यब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतः खण्डे वेलोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये नाम संवत्सरे अयने ऋतौ मासे पक्षे शुभतिथौ वासरयुक्तायां नक्षत्रयुक्तायां शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ। ममोपात समस्त दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थम् विशेषतः अस्माकं सहकुटुम्बानां क्षेमस्थैर्य वीर्यविजय आयुरारोग्य ऐश्वर्याणामभिवृद्ध्यर्थम् धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थम् सर्वाभीष्टशान्त्यर्थम् सर्वाभीष्टसिद्ध्यर्थम् समस्त मङ्गलावाप्त्यर्थम् अस्मिन् गृहे विद्यमान दारुपाषाणानि समस्तगृहनिर्माण उपकरणद्वारा जनित सकलदोष शापादिनिवृत्त्यर्थम् आदित्यादि नवग्रहदेवतानाम् अनिष्टनिरसनद्वारा शुभफलप्रदातृत्वसिद्ध्यर्थम् हितदृष्टि अहितदृष्टि परदृष्टि क्रूरदृष्टि वञ्चकदृष्ट्यादि सकलदृष्टिबाधा उपशमनार्थम् हितशत्रु अहितशत्रु परशत्रु अन्तःशत्रु बहिःशत्रु स्नेहशत्रु इत्यादि समस्त शत्रुबाधानिरसनार्थम् अस्मिन् गृहे निवसितानां मनसि दुःखं विना कष्टं विना पापं विना सुखजीवनप्राप्त्यर्थम् धनकनक वस्तुवाहन लक्ष्मीकटाक्षसिद्ध्यर्थम् शङ्कनिधि पद्मनिधिसहित कुबेरसम्पदवाप्त्यर्थम् श्रुति स्मृति पुराणोक्त फलप्राप्त्यर्थम् मम पुत्रपौत्रादिसहितस्य अस्मिन् नूतनगृहे चिरकाल सुखनिवासार्थम् नानाविधरोगादि सर्वोपद्रवशान्त्यर्थम् सम्पदायुरारोग्य द्विपद चतुष्पद नानाविध हिंसादोष परिहारद्वारा वास्तोः शुभदा संसिद्धये। वास्तुशान्तिमन्त्रजपपूजां करिष्ये। अपोपस्पृश्य पुण्याह वाचनम् वो इमं मे वरुणश्रुधीहममद्याज मृणय वामवस्युराजगे तत्त्वाय मे ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविद्भिः अहेणमानो वरुणेह भोद्युरुषगुं समान आयुः प्रमोषीः अस्मिन् कुम्भे वरुणं ध्यायामि आवाहयामि अध्यं समर्पयामि पाद्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि
वस्त्रं समर्पयामि गन्धान् धारयामि पुष्पैः पूजयामि ॐ वरुणाय नमः ॐ प्रचेतसे नमः ॐ अपाम्पतये नमः ॐ सुरूपिणे नमः ॐ तीर्थराजाय नमः ॐ मकरवाहनाय नमः ॐ जलाधिपतये नमः ॐ पाशहस्ताय नमः ॐ वरुणाय नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि कदलीफलं निवेदयामि कर्पूरनीयाजनं दर्शयामि समस्त राजोपचार देवोपचारान् समर्पयामि पुण्याहवाचन जपकर्मणि सर्वेभ्यः ब्राह्मणेभ्यो नमः ॐ दधिक्रामिण्णा अकर्षन् जिष्णोरश्वस्य वाजिनः सुरभिरामुखाकरत्रण आयोगुंषिदारिषत् आपोहिष्टामयो भुवस्तान पूज्ये दधातन महेरणाय चक्षसे यो वशिवतमोरथस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमापभोजस्य क्षया यजिन्वत आपो जनयता जनः हिरण्यवर्णाश्रुजयः पावकायाशुजातः कश्यपोजास्मिन्द्रः अग्नीया गर्भं दधिरे विरोपास्तान आपः सद्गृश्यो नाभवन्तो या सागुं राजा वरुणो जातिमध्ये सत्यानृते अपश्यञ्जनानाम् मधुश्च्युतः सुजयो याः पावकास्तान आपः सद्गृश्यो नाभवन्तो या सा आन् देवादिमि गृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्दन्ति शुक्रास्तान आपः सद्गृश्यो नाभवन्तो शिवेन मा चक्षुषा पश्यतापशिवया तनुवोपस्तुषतत्वचं मे सर्वागुम् अग्नेगम् रक्षुसदो हुवे वोमयिवर्चो बलमोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोदास पुनातु मा पुणन्तु मा देवजनाः पुणन्तु मनवोधिजा पुणन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गुम्रण यत्ते पवित्रमर्चिषि अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे उभाव्याम् देवसवितः पवित्रेण समेन च इदम् ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागात् यस्मी पक्मी स्तनवो वीतपृष्ठाः तयामदन्तः सदमाद्येषु वयग्स्यामपतयोरणीनाम् वैश्वानरो रश्मिभिर्वापुनातु वादप्राणेने शिरोमयो भूः द्यावा पृथिवीपयसापयोभिः ऋतावरीरङ्गिरे मा पुनीताम् बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्गशः येन दिव्येन ब्रह्मणा इदम् ब्रह्म पुणीमहे यः पावमानीरध्येति ऋषिभिः संमृतगम् रसम् सर्वगम् सपूतमश्नाति सुदितम् मातरिष्वना पावमानीर्यो अध्येति ऋषिभिः संमृतगम् रसम् तस्मै सरस्वती दुहे क्षीरगम् सर्पिर्मधूधकम् पावमाणी स्वस्तयनीः सुदुःखाधिपयस्वतीः ऋषिभिः संमृतो रसः ब्राह्मणेष्वमृतगम् हितम् पावमानीर्दिशन्तु नः इमल्लोक अथो अमुम् कामान् समर्दयन्तु नः देवैर्देवैः समाभृताः पावमाणी स्वस्तयनीः सुदुःखाहि घृतश्च्युतः ऋषिभिः संमृतो रसः ब्राह्मणेष्वमृतगम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते स च तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यम् पवित्रम्
सतोद्यावगुं हिरन्वयम् तेन ब्रह्मविदो भयम् भूतम् ब्रह्म पुणीमहे इन्द्रः सुनीति सह मा पुनात् सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रभृणाभिः पुनातु मा जातवेदा भूर्जयन्त्या पुनातु भूद्भुवः सुवः तच्छैरोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविद्भिः अहेडमानो वरुणेह भोद्विरुषगुं समान आयुः प्रमोषीः वरुणाय नमः वरुणम् यथास्थानम् प्रतिष्ठापयामि पुण्याह जलेन समस्तद्रव्यानि प्रोक्ष्य कलशपूजा कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रिताः मूले तत्र स्थितो ब्रह्म मध्ये मातृगणा स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथयजुर्वेदः सामवेदोऽप्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः आयान्तु देवपूजार्थम् दुरितक्षयकारकाः आवाहनम् अस्मिन् कुम्भे लक्ष्मीनारायणम् यायामि ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् अस्मिन् कुम्भे लक्ष्मीनारायणमावाहयामि अस्मिन् कुम्भे वाणी हिरण्यगर्भम् ध्यायामि ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् ॐ वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् अस्मिन् कुम्भे वाणी हिरण्यगर्भमावाहयामि अस्मिन् कुम्भे गौरी महेशं ध्यायामि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ गणाम्बिकायै विद्महे महातपायै धीमहि तन्नो गौरी प्रचोदयात् अस्मिन् कुम्भे गौरी महेशमावाहयामि अस्मिन् कुम्भे वास्तुपुरुषं ध्यायामि ॐ वास्तोऽश्वते प्रतिजानीत्यस्मान् स्वावेशो अनमीवो भवानः यत्त्वे महे प्रतितं न जुषस्व शन्न जेधि द्विपदे सञ्चतुष्पदे ॐ वास्तु पुरुषाय विद्महे भूमिपुत्राय धीमहि तन्नो वास्तु प्रचोदयात्
अस्मिन् कुम्भे वास्तु पुरुषमावाहयामि अस्मिन् कुम्भे दुर्गां ध्यायामि ॐ जातवेदसे सुनवामसो मम राति यतो निजहाति वेदः स नः पर्षदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गि प्रचोदयात् अस्मिन् कुम्भे दुर्गामावाहयामि अस्मिन् कुम्भे महागणपतिं ध्यायामि ॐ गणनान्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन् नोतिभिः सीदसाधनम् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् अस्मिन् कुम्भे महागणपतिमावाहयामि अस्मिन् कुम्भे क्षेत्रपालकं ध्यायामि ॐ क्षेत्रस्य पतिना वयगुम्भितेनेव जयामसि गामश्वं पोषयित्वा शनो मृडातीदृशे अस्मिन् कुम्भे क्षेत्रपालकमावाहयामि अस्मिन् कुम्भे अभयङ्करं ध्यायामि ॐ यत इन्द्रभयामहे ततो नो अभयं गृधि मघवञ्चघ्नितपतन्न भूतये विद्विषो विमृधो जहि स्वस्तिता विशस्पतिः वृत्रः विमृधो वशी वृषेन्द्रः पुरजेतुनः स्वस्तिता अभयङ्करः अस्मिन् कुम्भे अभयङ्करमावाहयामि अष्टदिक्पालकानाम् आवाहनम् अस्मिन् कुम्भे इन्द्रं ध्यायामि ऐरावतगजारूढं स्वर्णवर्णं किरीटिनं सहस्रनयनं शक्रं वज्रपाणिं विभावयेत् ॐ त्रातारमिन्द्रमभितारमिन्द्रगुं हवे हवे सुगमगुं शूरमिन्द्रम् उवेणुशक्रं पुरुहूतमिन्द्रग्स्वस्तिनो मघवादात्विन्द्रः अस्मिन् कुम्भे इन्द्रमावाहयामि अस्मिन् कुम्भे अग्निं ध्यायामि सप्तार्थिशंस बिभ्राणम् अक्षमालाकमण्डलम् ज्वालामालाकुलं देवं शक्तिहस्तम् अजासनम् ॐ त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासिशीष्टाः यजिष्टो वह्नितमश्वोषु च नो विश्वाद्वेदागुंसि प्रमुमुग्ध्यस्मत् अस्मिन् कुम्भे अग्निमावाहयामि अस्मिन् कुम्भे धर्मराजं ध्यायामि कृतान्तं महिषारूढं दण्डहस्तं भयानकं कालपाशधरं कृष्णं ध्याये दक्षिणदिक्पतिम् ॐ सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेऽधिराजा यस्मिन्नेनमभ्यषिञ्चन्तु देवाः तदस्य चित्रगुं हविषाय जाम अस्मिन् कुम्भे धर्मराजमावाहयामि अस्मिन् कुम्भे निरृतिं ध्यायामि रक्तनेत्रं शमारूढं नीलोत्पलदलप्रभुं
कृपाणपाणिमात्सरौघम् पिबन्तम् राक्षसेश्वरम्। ॐ असुम्वन्तमयजमानमिच्छस्येन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्च सातदिक्ता नमो देवि निरृते तुभ्यमस्तु। अस्मिन् कुम्भे निरृतिमावाहयामि, अस्मिन् कुम्भे वरुणम् ध्यायामि, नागपाशधरम् देवम् रक्तौघद्युतिविग्रहम् शशाङ्कधवलम् ध्यायेत् वरुणम् मकरासनम्। ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविद्भिः, अहेडमानो वरुणेहभोद्युरुषगुम् समान आयुःप्रमोषीः। अस्मिन् कुम्भे वरुणमावाहयामि, अस्मिन् कुम्भे वायुम् ध्यायामि, आपीनम् हरितच्छायम् विलोलध्वजधारिणम् प्राणभूतम् च भूतानाम् घृणिहस्तम् समीरिणम्। ॐ आणो नियद्भिः सतिनीभिरध्वरम् सहस्रणीभिरुपयाहि यज्ञम्, वायो अस्मिन् हविषिमादयस्व यूयम् पात स्वस्तिभिः सदा नः। अस्मिन् कुम्भे वायुमावाहयामि, अस्मिन् कुम्भे कुबेरम् ध्यायामि, कुबेरम् मनुजासीनम् सगर्वम् गर्वविग्रहम् स्वर्णच्छायम् गदाहस्तम् उत्तराधिपतिम् स्मरेत्। ॐ वयगुम् सोमव्रते तव मनस्तनूषु बिभ्रतः प्रजावन्तो अशीमहि, अस्मिन् कुम्भे कुबेरमावाहयामि, अस्मिन् कुम्भे ईशानम् ध्यायामि, ईशानम् वृषभारूढम् त्रिशूलम् व्याळधारिणम् शरश्चन्द्रसमाकारम् त्रिनेत्रम् नीलकण्ठकम्। ॐ तमीशानम् जगतस्तस्तुषस्पतिम् धियम् जिन्वमवते हूमहे वयम्, पूषा नो यथा वेदसामसद्वशे रक्षिता वायुरदब्धस्वस्तये। अस्मिन् कुम्भे ईशानमावाहयामि, नवग्रहावाहनम्, अस्मिन् कुम्भे सूर्यग्रहम् ध्यायामि, जपाकुसुमसङ्काशम् काश्यपेयम् महाद्युतिम् तमोरिम् सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम्। ॐ भास्कराय विद्महे महद्युतिकराय धीमहि तन्नः सूर्यः प्रचोदयात्। अस्मिन् कुम्भे सूर्यग्रहमावाहयामि, अस्मिन् कुम्भे चन्द्रग्रहम् ध्यायामि, दधिशङ्कतुषाराभम् क्षीरोदार्णवसम्भवम् नमामि शशिनम् सोमम् शम्भोर्मकुटभूषणम्। ॐ निशाकराय विद्महे कलानाथाय धीमहि तन्नश्चन्द्रः प्रचोदयात्। अस्मिन् कुम्भे चन्द्रग्रहमावाहयामि, अस्मिन् कुम्भे अङ्गारकग्रहम् ध्यायामि, धरणीगर्भसम्भूतम् विद्युत्कान्तिसमप्रभम् कुमारम् शक्तिहस्तम् च मङ्गलम् प्रणमाम्यहम्। ॐ अङ्गारकाय विद्महे भूमिबालाय धीमहि तन्नः कुजः प्रचोदयात्।
अस्मिन् कुम्भे अङ्गारकग्रहमावाहयामि। अस्मिन् कुम्भे बुधग्रहम् ध्यायामि। प्रियङ्गुकलिकाश्यामम् रूपेण प्रतिमम् बुधम् सौम्यम् सौम्यगुणोपेतम् तम् बुधम् प्रणमाम्यहम्। ॐ बुधग्रहाय विद्महे इन्दुपुत्राय धीमहि तन्नः सौम्यः प्रचोदयात्। अस्मिन् कुम्भे बुधग्रहमावाहयामि।